श्रीशुक उवाच नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीतशक्ति त्रितयाय देहिनाम् अन्तर्भवायानुपलक्ष्य वर्त्मने भूयो नमः सद्विजिनचिदे सताम् असम्भवायाखिल सत्त्वमूर्तये पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानाम् अनुमृग्य दाशुषे नमो नमस्ते स्वऋषभाय सात्वताम् विदूरकाष्ठाय मुहुर्योगिनाम् निरस्तसाम्यातिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः यत्कीर्तनं यत्स्मरणं यदीक्षणं यद्वन्दनं यश्रवणं यदर्हणं लोकस्य सद्यो विदुनोति कल्मषं तस्मै सुभद्राश्रवसे नमो नमः विचक्षणाय चरणोपसादनात् संगं युधस्योभयतोऽन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गतक्लमास् तस्मै सुभद्राश्रवसे नमो नमः तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विना यदर्पणम् तस्मै सुभद्राश्रवसे नमो नमः किराटहुनाद्रपुलिन्द्रपुल्कषा आभीरशुम्भा यवनाकषादयः येने च पापा यदपाश्रयाश्रयाः शुध्यन्ति तस्मै प्रभवेष्णवे नमः स एष आत्मात्मवतामधीश्वरः त्रयीमयो धर्ममयस्तपोमयः गतव्यलिकैरजशङ्करादिभिः वितर्क्य लिङ्गो भगवान् प्रसीदताम् श्रियापतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्दकवृष्णिसात्वतां प्रसीदतां मे भगवान् सतां पतिः यदङ्ग्रविद्यानसमाधिधौतया धियानुपश्यन्ति तत्त्वमात्मनः वदन्ति चैतत्कवयो यथार्षम् समे मुकुन्दो भगवान् प्रसीदताम् प्रचोदितायेन पुरा सरस्वती वितन्वताजस्य सतीं स्मृतिं स्वलक्षणा प्रादुरभूत्किलास्यतः समे ऋषीणां ऋषभ प्रसीदताम् भूतेर्महद्भिर्यमिमा पुरो विभुर्निर्मायशेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्टा भगवान् वचांसि मे हरे कृष्णा
Krishna Krishna Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare